तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततं कमलाकुचूचुककुङ्कुमतो नियतारुणितातुल नीलतनो कमलायतलोचन लोकपते विजयी भव वेङ्कटशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवत मौलिमने शरणागत वत्सल सारनिधे परिपालय मां वृषशैलपते। विना वेङ्कटेशं न नाथो न नाथ सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयश्च प्रयश्च। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः धूरसि धुर्वधुर्वन्तं धुर्वतञ्जोस्मान् धुर्वति तन्धुर्वजं वयं धुर्वामः। देवानामसि वन्नितमं सतितमं पपितमं जुष्टतमं देवहूतमं धूपं ग्रापयामि। चंद्रमा अप्संतरा सुपर्णो धावते दिवे रयिं पिशङ्गं बहुलं पुरस्पृहं हरिरेति कनिक्रदत। दीपं दर्शयामि धूपदीपान्तेन उपहारनैवेद्यं निवेदयामि। चतुरस्त्रमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधायेत। गायत्री मन्त्रेण पात्रान् सम्प्रोक्षयेत। धेनुमुद्रयाम् अमृतीकृत्य ग्रासमुद्रयां प्रादर्शयेत। सत्यं वर्हिञ्जामि नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पाण्यं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा।